हरिः ओम्। श्रीमद्भागवत महापुराणम् प्रथमः स्कन्धः एकादशोऽध्यायः। सूत उवाच आनर्तान् स उपव्रज्य सवृद्धान् जनपदान् स्वगान् दद्मौ दरवरं तेषां विषादं समयन्निव स उच्चकाशे धवलोदरोदरोऽप्युरुक्रमस्याधरशोणशोणिमा दाद्मायमानः करकञ्जसम्पुटे यथाब्जखण्डे कलहं स उत्स्वनः तमुपसृत्य निनदं जगद्भयभयावहं प्रत्युत्ययु प्रजा सर्वा भर्तृदर्शनलालसा तत्रोपनीतबलयो रविर्दीपनिवादृताः आत्मरामं पूर्णकामं निजलाभेन नित्यदा प्रत्युत्फुल्लमुखा प्रोचुर्हर्षगद्गदया गिरा पितरं सर्वसुहृदमवितारमिवार्भका नतास्मते नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परः प्रभुः भवाय नस्त्वं भव विश्वभावनः त्वमेव माता च सुहृत्पतिः पिता त्वं सद्गुरुर्न परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथ भवता स्म यद्वयं त्रैविष्टपानामपि दूरदर्शनं हेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगम् यद्यम्बुजाक्षापससार भो भवान् कुरुन्मधुन्वाथ सुहृद्दि दृक्षया तत्राप्तकोटिप्रतिमक्षणो भवेत् रविं विनक्ष्णोरिव नस्तवाच्युत इति चोदीरिता वाचा प्रजानां भक्तवत्सलः शृण्वानुग्रहं दृष्ट्या पृतन्वन् प्राविशत्पुरीम् मधुभोजदशार्हारः कुकुरान्धकवृष्णिभिः आत्मतुल्या बलिर्गुप्तां नागिर्भोगवतीमिव सर्वर्तु सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्वृतपद्माकरश्रियम् गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैरन्तः प्रतिहता तपाम् सम्मार्जितमहामार्गरथ्यापणकचत्वरां सिक्तां गन्धजलैर्रुप्तां फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि गृहाणां च दध्यक्षतफलेक्षुभिः अलङ्कृतां पुण्यकुम्भैर्बलिभिर्धूपदीपकैः निशम्य पृष्ठमायान्तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बोजाम्बवती सुतः प्रहर्ष वेगोश्च शितशयनासनभोजनाः वारणीन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः शङ्खतुर्यनिनादेन ब्रह्मघोषेण चादृताः प्रत्युज्जग्मुरथिर्हृष्टा प्रणयागतसाध्वसाः वारमुख्याश्च सतशो यानिस्तदर्शनोत्सुकाः लसत्कुण्डलनिर्भाता कोलावदनश्रियः नटनर्तकगन्धर्वा सुतमागधवन्दिनः गायन्ति चोत्तमश्लोकचरितानि अद्भुतानि च भगवंस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसङ्गम्य सर्वेषां मानमाददे प्रह्वाविवादनश्लेष करस्पर्शस्मृतिक्षणैः आस्वस्य चास्वपाकेभ्यो वरैश्चाभिमतेर्विभुः स्वयं च गुरुविप्रैः सदारैः स्थविरैरपि आशीर्भिर्युज्यमानोन्यैर्वन्देभिश्चाविशत्पुरम् राजमार्गं गते कृष्णे द्वारकाया कुलस्त्रियः हर्म्यान्यारुरुहुर्विप्र तदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हि दृशः श्रियो न धामाङ्गमच्युतम् श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजम् सितातपत्रव्यजनैरुपस्कृतः पशूनवर्षैरविवर्षितः पथि विषङ्गवासा वनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तु गृहं पित्रोः परिस्वक्त्रः स्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा तापुत्रमङ्गमारोप्य निहस्नुतपयोधराः हर्ष विफलितात्मानः शिशिचुर्नेत्रजलजलैः
तथा विशत्स्वभवनं सर्वकाममनुत्तमं प्रसादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं पोष्य गृहाणुपागतं विलोक्य सञ्जातमनो महोत्सवाः उत्तस्थुरारात् सहसासनाशयात् साकं रतिर्वीडितलोचनाननाः तमात्मजरिदृष्टिवीरान्तरात्मना दुरन्तभावा बरिरेबिरे पतिं निरुद्धमप्यास्त्रवदम्बुनित्रयोर्विलज्जतीनां भृगुवर्य वैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतस्तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे का विरमेत तत्पदात् चलापि यच्छिर्ण जहाति कर्हि चेत् एवं नृपाणाक्षितिभारजन्मना मक्षोहिणीभिः परिवृत्त तेजसां विधाय वैरं स्वसनो यथानलं मिथो बधेनो परतो निरायुधः स एष नरलोकेऽस्मिन् नवतीर्ण स्वमायया रेमि स्त्रीरत्नकूटस्थो भगवान् प्रकृतो यथा उद्दामभावपिशुना मलवल्गुहास वीडावलोकनिहतो मदनोऽपि यासां संमुह्य चापमजहात् प्रमदोत्तमास्ता यस्येन्द्रियं विमथितुं कुहकैर्नशेकुः तमयं मन्यते लोको यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं व्यापृण्वानं यतो बुधः एतदृशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तथा श्रया तं मे निरेवला मूढा स्त्रैणं चानुव्रतं रः अप्रमाणा विदो भर्तुरीश्वरं मतयो यथा श्रीमद्भागवते महापुराणे परमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने कृष्णद्वारका प्रवेशो नाम एकादशोत्सवः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।